अथ द्वितीयोऽध्यायः विनियोगः। ॐ मध्यं चरित्रस्य विष्णुर्ऋषिर्महालक्ष्मीर्देवता पुष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थं मध्यं चरित्रजपे विनियोगः। ध्यानम् ॐ अक्षस्रक्परशुं गदेशकुलिशं पद्मं धनुस्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे शैरिभमर्दिनीमिहिमः लक्ष्मीं सरोजस्थितां लक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महिषेऽसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुणध्वजौ यथा वृत्तं तयोस्तदवन् महिषासुरचेष्टितं त्रिदशाः कथयामासुर्देवाभिभव विस्तरम् सूरेन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वममरारिविचेष्टितं शरणं वः प्रपन्ना स्मो वधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकार कोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात् ततः निश्चक्राम महत्तेजो ब्रह्मणा शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत् अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं तदृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं द्विषा यदभोक्षाम्भवं तेजस्तेना जायत तन्मुखं यां मेञ्चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्गतेजसा वसूनां चाकराङ्गुल्यः कौवेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं यज्ञे तथा पावक तेजसा भ्रुवौ च सन्धययोस्तेजः श्रवणामनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दिताः शूलं शूलात् विनिष्कृत्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्य हुतासनः
मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाद्य कुलिशातमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुम् समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याचर्म च निर्मलं क्षीरोद्राश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरवान् सर्वबाहुषु नूपुरौ विमलौ तद्वद ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अमलान् पङ्कजां मालां शिरस्यूरसि चापराम् आददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् इममानमाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितम् नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिताननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानुभूत् चुक्षुभुः सकलालोका समुद्राश्च च कम्पिरे चचालमसुधा चेलुः सकलाश्च महीधराः जयति देवाश्च मुदा तामूचुः सिंहवाहिनीम् तुष्टपुरमुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुतस्थुरुदायुधाः आह किमेतदिति क्रोधादाभास्य महिषासुरः अभ्यधावत तं शब्दमशेषैरसुरैः सा ददर्श ततो देवीं व्याप्तलोकत्रयां तुषः पदाक्रान्त्यानतभुवं किरीटोल्लिखिताम्बरां क्षोभिता शेषपातालां दुर्जयनिःश्वनेन ताम् दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरं महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः खड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः 50 नियुतैरसिलोमा महासुरः अयुतानां शतैः खड्भिर्वास्कलो यूधे रणे गजवाजसहस्रौघैरनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् युध्यत बिडालाख्यो युतानां च 50 युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुधशो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दपालैश्च
शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचित् चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु एतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिक्षेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धुतसटो देव्यावाहनकेसरी चचारसुरसैन्येषु वनेषु विवहुतासनः निःश्वासान् मुमुचेयांश्च युध्यमाना रणेऽम्बिका तयैव सद्यः सम्भूता गणाः शतसहस्रशः युधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्तो शुरगणान् देवी शक्त्युपबृंहिताः अवादयन्त पट्टहान् गणाशङ्खास्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च सदसो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वन्विमोहितान् असुरान् भुविपाशेन बधवा चान्यान् कर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुवि शेरते बेमुश्च केचिद् रुधिरं मुशलेन भृशं हताः केचिन्निपतिता भूमौ भिन्नाः स्थूलेन वक्षसि निरन्तराः सरौघेण कृताः केचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चित् बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषा मन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरूर्व्यां महासुराः एकवाहवक्षिचरणाः केचिद्देव्या दुधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुधैर्देव्या गृहीत परमायुधाः न नृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाक्षिन्नशिरसः खड्गशक्तिर्यष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागास्त्वैरसुरैश्च वसुन्धरा आगम्य सा भवत्तत्र यत्राभूत्स महारणः शोणितौघा महानद्यः सत्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् छडेन तन्महासैन्यमसुराणां तथाम्बिका निन्नेक्षयं यथा वहनिस्तृणदारुमहाचयम् स च सिंहो महानाद मुतसृजन् भूतकेशरः शरीरेभ्यो मरारीणामशून्निव विचिन्वति देव्या गणैश्च तैस्तत्र वृतं युद्धं महासुरैः यथैषां तुतुषुर्देवाः पुष्पवृष्टिमुजो दिवि ॐ जय जय श्रीमार्कण्डेय पुराणे सावर्णिके मनवन्तरे देवी माहात्म्ये महिषासुरसैन्यनां द्वितीयः।